ॐ श्री परमात्मने नमः। ॐ नमो भगवते वासुदेवाय नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। ॐ विश्वं विष्णु वसट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवं स्थाणु भूतादिनिधि अव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भु आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूत त्रिकुबः धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृत्य आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिसर्वादि अच्युतः वृषाकपि अमेयात्मा सर्वयोगविनिःसृतः वसुमना सत्यः शमात्मा शमितं शमा अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनि शुचिस्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वक्षेणो जनार्दनः वेदो वेदविदम् अभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टा चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाधृतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधिक् महेश्वासो महीभर्ता श्रीनिवासः शतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनो हंसः सुपर्णो भोजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्वतात्मा सुरारिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषस्त्रग्वी वाचस्पति उदारधि अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वहिनी अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधिक् विश्वभुक् विभु सत्कर्ता सत्कृतः साधु जह्नु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत्सुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः
वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नेकरूपो बृहद्रूप शिपिविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाश आत्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रः चन्द्रासुभास्करः द्युतिः अमृतासुद्भवो भानु ससबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवत्नाथ पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः युगादिकृद्युगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टाविशिष्टशिष्टेष्ट शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपामः निद्रधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो ध्रुवो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारिणः तारा सूरः सौरी जनेश्वरः अनुकूलशतावर्ता पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमा समज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः विक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमितासनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररिद्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो ज्ञेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदा पृथवा पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो अभूधर्मयुपो महामख नक्षत्रनेमी नक्षत्री क्षमः क्षामा समीहनः यज्ञः इज्यो महेज्यश्च क्रतुः सत्रं शतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितः क्रोधो वीरबाहुविदारणः स्थापनः स्तवशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सत् अक्षर अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गर्भस्तिनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिं गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतः सोमः पुरुजितः पुरुषोत्तमः विनयो जय सत्यसङ्घो दादर्शः सत्वतां पतिः जीवो विनयतां साक्षी मुकुन्दो अमितविक्रमः अम्बो निधिरन्तात्मा महोदधीशयो अन्तकः अजो महार्हा स्वाभाव्यो
जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्थिदशार्धक्षो महाशृङ्गः कृतात्कृतः महावराहो गोविन्द सुवेशा कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तचक्रगदाधरः वेदाश्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवि स्प्रकः सर्वदृग्व्यासो वाचस्पति अयोनिजः त्रिशामा शामगः श्याम निर्वाणभीखजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्त्राष्ट मुकुन्दा कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषक्प्रियः अनिर्वती व्रतात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदा श्रीसा श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णसंवृतः चक्षुर्निशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अचिर्मनाचितः कुक्षो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केरिहा हरि कामदेव कामपाल कामी कान्तकृतागमः अनिर्देश्य वपो विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तभ्यप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णपूरयितां पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वासुर्रेता वसुप्रदः वसुप्रदो वसुदेवा वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो दृप्ता दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्ति अमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्ति सदाननः एकोनैकः सवः कं किं यत्तन्मनुमुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गचन्दनागतिः वीरः विषमः शून्यो धृताशीरचलच्चलः अमानीमानदो मान्यो लोकस्वामीति लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यङ्गो नेकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुर्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतस्तुत्यवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः
उद्भवा सुन्दरः सुन्दो रत्ननाभसुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजये सुवर्णविन्दुरक्षोभ्यः सर्ववाङ्गीगरेश्वरः महाहदो महागर्तो महाभूतो महानिदा कुमुदः कुन्दरः कुन्द पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वश्चाणूराद्रिनिषूदनः सहस्रार्ची सप्तजिह्वा सप्तेधा सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वस्य प्राग्वशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमः श्रमणः श्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजितः सर्वसन्हो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्यो हर प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिहृद्भुग्विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हूतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विष्टः सदामर्षि लोकधिष्ठानमद्भुतः सनातः सनातनः तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः औरुद्रकुण्डली चक्री विक्रमूर्जितशासनः शब्दातिक्शब्दशः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणा दक्षिणावरः विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतातिः पुण्यो स्वस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्यो भयापः चतुरस्रवो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूभवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदा प्रणवः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्योजराजिगः भूर्भुवः स्वरतृस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत् यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत् यज्ञविह्य मननामननाद एव च। ॐ विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवं स्थाणु भूतादीनिधि अव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भु आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूत त्रिकुभः धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः
हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृत्य आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिसर्वादि अच्युतः वृषाकपि अमेयात्मा सर्वयोगविनिःसृतः वसुवसुमना सत्यः शमात्मा शमितं शमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनि शुचिस्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वक्षेणो जनार्दनः वेदो वेदविदम् अभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टा चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाधृतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधिक् महेश्वासो महीभर्ता श्रीनिवासः शतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनो हंसः सुपर्णो भोजगोत्तमः हिरण्यनाभः श्रुतपा पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्वतात्मा सुरारिः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषस्त्रग्वी वाचस्पति उदारधि अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वहिनी अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधिक् विश्वभुक् विभु सत्कर्ता सत्कृतः साधु जह्नु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत्सुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाश आत्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रः चन्द्रासुभास्करः द्युतिः अमृतासुद्भवो भानु ससबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवत्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः युगादिकृद्युगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टाविशिष्टशिष्टेष्ट शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपामः निद्रधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो ध्रुवो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः
अशोकः तारणः तारा सूरः सौरी जनेश्वरः अनुकूलसतावर्ता पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमा समज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः विक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमितासनः उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररिद्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो न्येयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदा पृथवा पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो अभूधर्मयुपो महामख नक्षत्रनेमी नक्षत्री क्षमः क्षामा समीहनः यज्ञः इज्यो महेज्यश्च क्रतुः सत्रं शतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितः क्रोधो वीरबाहुविदारणः स्थापनः स्तवशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मे सद् अक्षर अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गर्भस्तिनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिं गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतः सोमः पुरुजितः पुरुषोत्तमः विनयो जय सत्यसङ्घो दादर्शः सत्वतां पतिः जीवो विनयतां साक्षी मुकुन्दो अमितविक्रमः अम्बो निधिरन्तात्मा महोदधीशयो अन्तकः अजो महार्हा स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्तिदशार्धक्षो महाशृङ्गः कृतात्कृतः महावराहो गोविन्द सुवेशः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तचक्रगदाधरः वेदाश्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वा खण्डपरशुर् दारुणो द्रविणप्रदः दिवि स्प्रकः सर्वदृग्व्यासो वाचस्पति अयो निजः त्रिशामा शामगः शाम निर्वाणभीखजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्त्राष्ट मुकुन्दः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषक्प्रियः अनिर्वती व्रतात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतां वरः
श्रीदा श्रीसा श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः श्वङ्गः सतानन्दो नन्दज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णसम्प्रतः चक्षुर्निशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अचिर्मनाचितः कुक्षो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केरिहा हरि कामदेव कामपाल कामी कान्तकृतागमः अनिर्देश्य वपो विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यस्तभ्यप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णपूरयितां पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वासुर्रेता वसुप्रदः वसुर्प्रदो वसुदेवा वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतवासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो दृप्ता दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्ति अमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्ति शताननः एकोनैकः सवः कं किं यत्तन्मनुमुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गचन्दनागतिः वीरः विषमः शून्यो धृताशीरचलच्चलः अमानीमानदो मान्यो लोकस्वामीति लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यङ्गो नेकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुर्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतस्तुत्यवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभसुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववाङ्गीगरेश्वरः महाहदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्द पर्जन्य पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वश्चाणूराद्रिनिषूदनः सहस्रार्ची सप्तजिह्वा सप्तेधा सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वस्य प्राग्वशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमः श्रमणः श्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजितः सर्वसंहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्यो हर प्रियकृत्प्रीतिवर्धनः
विहाय सगतिर्ज्योतिः सुरुचिहृद्भुग्विभो रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो होतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विष्टः सदामर्षि लोकधिष्ठानमद्भुतः सनातः सनातनः तमः कपिलः कपिरव्ययः स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः औरुद्रकुण्डली चक्रे विक्रमूर्जितशासनः शब्दातिक्शब्दशः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणावरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतातिः पुण्यो स्वस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्यो भयापः चतुरस्रवो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूभवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदा प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्योजराजिगः भूर्भुवः स्वरतृस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत् यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत यज्ञविह्य मननाद एव च। श्रीकृष्ण अष्टोत्तर शतनाम स्तोत्रम्। श्रीगोपालकृष्णाय नमः। श्रीशेष उवाच ॐ अस्य श्री कृष्ण अष्टोत्तर शतनाम स्तोत्रस्य श्रीशेष ऋषिः अनुष्टुप् छन्दः श्रीकृष्णो देवता। श्रीकृष्ण अष्टोत्तर शतनाम जपे विनियोगः। ॐ श्रीकृष्ण कमलानाथो वासुदेवः सनातनः वासुदेवात्मज पुण्यो लीलामानुषविग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तच्चक्रा सिंहशङ्खादुदायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रह नवनीतविलिप्ताङ्गो नवनीतनटो नगः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशत्रिसहस्रेश स्त्रीभङ्गी मधुराकृतिः सुखवागमृताब्धिन्दु गोविन्दो गोविन्दापतिः वत्सवाट्चरो नन्तो धेनुकासुरभञ्जनः तृणीकृतृणावर्तो यमलार्जुनभञ्जनः उत्तानतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः
इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामः जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हन्ता नरनारायणात्मजः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाडूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाभ्यसनकर्षकः शिशुपालशिशुच्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामा रतो जयी सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरबलान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिवर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधि कालियफणिमालिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगासनवाहनः जलक्रीडासमासक्तः गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नाम् अष्टोत्तरं शतं कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्रीकृष्ण अष्टोत्तरशतनाम स्तोत्रम्। श्रीगोपालकृष्णाय नमः। श्रीशेष उवाच ॐ अस्य श्रीकृष्ण अष्टोत्तरशतनाम स्तोत्रस्य श्रीशेष ऋषिः अनुष्टुप् छन्दः श्रीकृष्णो देवता श्रीकृष्ण अष्टोत्तरशतनाम जपे विनियोगः। ॐ श्रीकृष्ण कमलानाथो वासुदेवः सनातनः वासुदेवात्मज पुण्यो लीलामानुषविग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः
चतुर्भुजा तच्चक्रा सिंहशंखदुदायुधः देवकी नंदनः श्रीशो नंदगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रह नवनीतविलिप्ताङ्गो नवनीतनटो नगः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशत्रिसहस्रेश स्त्रीभङ्गी मधुराकृतिः सुखवागमृताब्धिन्दु गोविन्दो गोविन्दापतिः वत्सवाट्चरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृतृणावर्तो यमलार्जुनभञ्जनः उत्तानतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामः जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हन्ता नरनारायणात्मजः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाडूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाभ्यसनकर्षकः शिशुपालशिशुच्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामा रतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरवलान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिवरहावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधि कालियफणिमालिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगासनवाहनः जलक्रीडासमासक्तः गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नाम् अष्टोत्तरं शतं कृष्णनामामृतं नाम
परमानन्दकारकम् अत्युपद्रवदोषग्नं परमायुष्यवर्धनम् इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्रीकृष्ण अष्टोत्तरशतनाम स्तोत्रम्। श्रीगोपालकृष्णाय नमः। श्रीशेष उवाच ॐ अस्य श्री कृष्ण अष्टोत्तरशतनाम स्तोत्रस्य श्रीशेष ऋषिः अनुष्टुप् छन्दः श्रीकृष्णो देवता। श्रीकृष्ण अष्टोत्तरशतनाम जपे विनियोगः। ॐ श्रीकृष्ण कमलानाथो वासुदेवः सनातनः वासुदेवात्मज पुण्यो लीलामानुषविग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजा तच्चक्रा सिंहशङ्खादुदायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रह नवनीतविलिप्ताङ्गो नवनीतनटो नगः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशत्रिसहस्रेश स्त्रीभङ्गी मधुराकृतिः सुखवागमृताब्धिन्दु गोविन्दो गोविन्दापतिः वत्सवाट्चरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृतृणावर्तो यमलार्जुनभञ्जनः उत्तानतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामः जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हन्ता नरनारायणात्मजः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाडूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाभ्यसनकर्षकः शिशुपालशिशुच्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो
विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामा रतो जये सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरवलान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिवर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधि कालियफणिमालिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगासनवाहनः जलक्रीडासमासक्तः गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नाम् अष्टोत्तरं शतं कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्रीकृष्ण अष्टोत्तरशतनाम स्तोत्रम्। श्रीगोपालकृष्णाय नमः। श्रीशेष उवाच ॐ अस्य श्रीकृष्ण अष्टोत्तरशतनाम स्तोत्रस्य श्रीशेष ऋषिः अनुष्टुप् छन्दः श्रीकृष्णो देवता श्रीकृष्ण अष्टोत्तरशतनाम जपे विनियोगः। ॐ श्रीकृष्ण कमलानाथो वासुदेवः सनातनः वासुदेवात्मज पुण्यो लीलामानुषविग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजा तच्चक्रा सिंहशङ्खदुदायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रह नवनीतविलिप्ताङ्गो नवनीतनटो नगः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशत्रिसहस्रेश स्त्रीभङ्गी मधुराकृतिः सुखवागमृताब्धिन्दु गोविन्दो गोविन्दापतिः वत्सवाट्चरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृतृणावर्तो यमलार्जुनभञ्जनः उत्तानतालभेत्ता च
तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामः जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हन्ता नरनारायणात्मजः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाडूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाभ्यसनकर्षकः शिशुपालशिशुच्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामा रतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरवलान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिवरहावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधि कालियफणिमालिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगासनवाहनः जलक्रीडासमासक्ता गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नाम् अष्टोत्तरं शतं कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् इति श्रीनारदपञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।